देवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गहनं प्रशस्य देवीया सर्वपापहरं शिवं घृतक्षीरप्रदातावो घृतयोन्यो घृतोद्भव घृतनद्यो घृतावर्ता स्थामे सन्तु सदा गृहे घृतमे हृदये नित्यं घृतनाभ्यां प्रतिष्ठितां घृतं सर्वेषु गात्रेषु घृतमे मनसि स्थितं गावो मामघृतो नित्यं गावपृष्ठत एव च गावो मे सर्वतश्चैव गवा मध्ये वसाम्यहम् इत्याचम्य जपेत्यायं प्राचच्य पुरुषस्तदा यद्भन्न करुते पापं तस्मात् स परिमुच्यते। जय गोमाता जय गोमाता। अथ प्रथमोऽध्यायः अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवा चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं चमूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैभश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाये तानि बोध द्विजोत्तमा नायका मम सैन्यस्य सन्नाद्धं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे तप्तजीविताः नानाशस्त्रप्रहरणः सर्वे युद्धविशारदः अपर्याप्तं तदास्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषाम्